श्रीमद्भागवते महापुराणे पंचमस्कन्धे अथ षष्ठोऽध्यायः। राजोवाच ननूनं भगव आत्मा रामाणां योगसमीरितज्ञानावभर्जितकर्मबीजानाम् ऐश्वर्याणि पुनः क्लेशदानि भवितुमर्हन्ति यदृच्छयोपगतानि। ऋषिरुवाच सत्यमुक्तं किन्त्विह वा एकेन मनसोऽद्धा विश्रम्भम् अनवस्थानस्य शठकिरात इव सङ्गच्छन्ते। तथा चोक्तं न कुर्यात् कर्हिचित् सख्यं मनसि ह्यनवस्थिते यद्विश्रम्भाच्चिराच्चीर्णं च स्कन्दतप ऐश्वरं नित्यं ददाति कामस्य छिद्रं तमनुयेरयः। योगिनः कृतमैत्रस्य पत्युर्जायेव पुंश्चली कामो मन्युर्मदो लोभः शोकमोहभयादयः कर्मबन्धश्च यन्मूलः स्वीकुर्यात् को नु तद्बुधः। अथैवमखिललोकपालललामोऽपि विलक्षणैः जडवदवधूतवेषभाषाचरितैः अविलक्षितभगवत्प्रभावो योगिनां साम्परायविधिमनुशिक्षयन् स्वकलेवरं जिहासुः आत्मन्यात्मानम् असंव्यवहितम् अनर्थान्तरभावेनान्वीक्षमाण उपरतानुवृत्तिरुपरराम। तस्य वा एवं मुक्तलिङ्गस्य भगवत ऋषभस्य योगमायावासनया देह इमां जगतीमभिमानाभासेन सङ्क्रममाणः कोङ्कवेङ्ककुटकान् दक्षिणकर्णाटकान् देशान् यदृच्छयोपगतः। कुटकाचलोपवन आस्यकृताश्मकबल उन्माद इव मुक्तमूर्धजो असंवीत एव विचचार। अथ समीरवेगविधूतवेणुविकर्षणजातोऽग्रदावानलः तद्वनमालेलिहानः सह तेन ददाह। यस्य किलानुचरितमुपाकर्ण्य कोङ्कवेङ्ककुटकाणां राजार्हन्नामोपशिक्ष्य कलावधर्म उत्कृष्यमाने भवितव्येन विमोहितः स्वधर्मपथमकुतो भयमपहाय कुपथपाखण्डमसमञ्जसं निजमनीषया मन्दः सम्प्रवर्तयिष्यते। येन हवावकलौ मनुजापसदा देवमाया मोहिताः स्वविधिनियोगशौचचारित्रविहीना देवहेलनान्यपव्रतानि निजनिजेच्छया गृह्णाना अस्नानानाचमना शौचकेशोल्लुञ्छनादीनि कलिनाधर्मबहुलेनोपहतधियो ब्रह्मब्राह्मणयज्ञपुरुषलोकविदूषकाः प्रायेण भविष्यन्ति। ते च ह्यर्वाक्तनया निजलोकयात्रयान्धपरम्परया आश्वस्तास्तमस्यन्धे स्वयमेव प्रपतिष्यन्ति। अयमवतारो रजसोपप्लुतकैवल्योपशिक्षणार्थः तस्यानुगुणान् श्लोकान् गायन्ति। अहो भुवः सप्तसमुद्रवत्या द्वीपेषु वर्षेष्वधिपुण्यमेतत् गायन्ति यत्र त्यजना मुरारेः कर्माणि भद्राण्यवतारवन्ति। अहोऽनुवंशो यशसावदातः प्रय्यव्रतो यत्र पुमान् पुराणः कृतावतारः पुरुषः स आद्यः चचारधर्मं यदकर्महेतुं कोऽन्वस्य काष्ठामपरोऽनुगच्छेत् मनोरथेनाप्यभवस्य योगी यो योगमाया स्पृहयत्युदस्ता ह्यसत्तया येन कृतप्रयत्नाः। इति हस्म सकलवेदलोकदेवब्राह्मणगवां परमगुरोः भगवत ऋषभाख्यस्य विशुद्धाचरितमीरितं पुंसां समस्तदुश्चरिताभिहरणं परममहामङ्गलायनम् इदमनुश्रद्धयोपजितयानुशृणोति आश्रावयति वा वहितो भगवति तस्मिन् वासुदेव एकान्ततो भक्तिरणयोरपि समनुवर्तते। यस्यामेव कवय आत्मानमविरतं विविधवृजिनसंसारपरितापोपतप्यमानमनुसवनं स्नापयन्तः तयैव परया निर्वृत्या ह्यपवर्गमात्यन्तिकं परमपुरुषार्थमपि स्वयमासादितं नो येवाद्रियन्ते भगवदीयत्वेनैव परिसमाप्तसर्वार्थाः। राजन्पतिर्गुरुललं भवतां यदूनां
दैवं प्रियः कुलपतिः क्व च किङ्करो वः अस्त्वेवमङ्गभगवान् भजतां मुकुन्दो मुक्तिं ददाति कर्हिचित् स्मरणभक्तियोगं नित्यानुभूतनिजलाभनिवृत्ततृष्णः श्रेयस्य तद्रचनया चिरसुप्तबुद्धेः लोकस्य यः करुणया भयमात्मलोकम् आख्यान्नमो भगवते ऋषभाय तस्मै इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे षष्ठोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।